शनि वज्रपञ्जर कवचं नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितास्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं ऋषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरैरिदमनुत्तमं कवचं देवतावासं व्रजं पञ्जरसङ्गकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। अथ श्रीशनिव्रजपञ्जरकवचम्। ॐ श्रीं शनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कटं भुजौ पातु महाभुजः स्कन्दौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुञ्चिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः फलश्रुतिः इत्येतत्कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्यजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थो सूर्यसूते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थदोषान् नाशयते सदा उन्मलग्रस्थितान् दोषान् सर्वान् नाशयते प्रभुः इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं सम्पूर्णम्।